अथ लक्ष्मीचन्द्रलाम्बा अष्टोत्तरशतनामावली ॐ श्रीचन्द्रलाम्बा महामाया शाम्भवी शङ्खधारिणी परमानन्दा कालरात्री कपालिनी कामाक्षी वत्सला प्रेमा कामरूपिनी। कौमोदकी कौलहन्त्री शङ्करी भुवनेश्वरी खड्गहस्ता शूलधरा गायत्री गरुडासना मुण्डमथना चण्डिका चक्रधारिणी जयरूपा जगन्नाथा ज्योतिरूपा चतुर्भुजा जयनी जीविनी जीवा जीवनाजयवर्धिनी तापग्नी त्रिगुणाद्धात्री तापत्रयनिवारिणी दानवान्तकरी दुर्गा दीनरक्षादयापरी धर्मदात्री धर्मरूपा धनधान्यविवर्धिनी नारायणी नारसिंही नागकन्यानगेश्वरी निर्विकल्पा निराधारी निर्गुणा गुणवर्धिनी पद्महस्ता पद्मनेत्री पद्मा पद्मविभूषिणी भवानी परमेश्वर्या पुण्यदा पापहारिणी भ्रमरी भ्रमराम्भा च भीमरूपा भयप्रदा भाग्योदयकरी भद्रा भवानी भक्तवत्सला महादेवी महाकाली महामूर्तिर्महानिधि मेदिनी मोदरूपा च मुक्ताहारविभूषणा मन्त्ररूपा महावीरा योगिनी योगधारिणी रमारमेश्वरी ब्राह्मी रुद्राणी रुद्ररूपिणी राजभूषा राज्ञी राजसुपूजिता पद्मावती च अम्बा ब्राह्मणी ब्रह्मधारिणी विशालाक्षी भद्रकाली पार्वती वरदायिनी सगुणा निश्चला नित्या नागभूषा त्रिलोचनी हेमरूपा सुन्दरी च सन्नतिक्षेत्रवासिनी ज्ञानदात्री ज्ञानरूपा रजोदारिद्र्यनाशिनी अष्टोत्तरशतं दिव्यं चन्द्रलाप्रीतिदायकम् इति श्रीमार्कण्डेयपुराणे सन्नतिक्षेत्रमहात्म्ये श्रीचन्द्राष्टोत्तरशतनामस्तोत्रं सम्पूर्णम् अथ श्रीचन्द्रलापरमेश्वरी अष्टकम् ॐ श्रीचन्द्रलाम्बिका चन्द्रवदने चन्द्रबिम्बिका क्षेत्रसाधने चन्द्रमुकुटे क्षेत्रमण्डले पाहि चन्द्रले पातु माङ्गले दग्धपातकी दीनरक्षिणी दर्पदायकी दैत्यसंहरे दयासागरे देवी हिङ्गुले पाहि चन्द्रले पातु माङ्गले लाभदायिनी लोकपालिके लास्यदर्शिनी लोलमालिके लावण्यवर्धिनी लक्षिणीतले पाहि चन्द्रले पातु माङ्गले परब्रह्मणि पापनाशिनि पद्मलोचने पाशभूषणे पतङ्गे दुभे पादयुगले पाहि चन्द्रले पातु माङ्गले रूपसुन्दरी रक्तवस्त्रके रत्नशृङ्गरे रमाशारदा देवी हिङ्गुले पाहि चन्द्रले पातु माङ्गले मेघकारिणि मोक्षदायिनि मेरुशिखरे मेघश्यामले पाहि चन्द्रले पातु माङ्गले स्वस्ति सौम्यति सत्यवादिनि स्वामी सन्नति सेतुभैदिनी स्वात्मा सौख्यदा सारशीतले पाहि चन्द्रले पातु माङ्गले रुद्धिबुद्धिदा अलङ्कृत्वा रुद्धिसिद्धिदा राजषट्पदी रिक्तच्छेदिनीरक्तमत्कुले पाहि चन्द्रले पातु माङ्गले इति श्रीमच्छङ्कराचार्यविरचितश्रीचन्द्रलापरमेश्वरी अष्टकं सम्पूर्णम्